नमस्ते प्रिय प्रेक्षक। अतः श्रीमद मेल्पत्तूर नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् गजेन्द्रमोक्षमिति षड्विंशतितम दशकात् समुद्धृतः तृतीयः श्लोकः अहमत्र पठामि। दुग्धाम्भोदेर्मध्यभाजि त्रिगूढे क्रीडन् शैले यूधपोऽयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। अतः श्लोकस्य पदच्छेदः। दुग्धाम्भोदेः मध्यभाजि त्रिगूढे क्रीडन् शैले यूधवः अयं वशाभिः सर्वान् जन्तून् अत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र न उत्कर्षलाभः। अथ अन्वयः। अयं यूधवः दुग्धाम्भोदेः मध्यभाजि त्रिगूढे शैले वशाभिः साकं क्रीडन् शक्त्या सर्वान् जन्तून् अत्यवर्तिष्ठ त्वद्भक्तानाम् उत्कर्षलाभः कुत्र न। अन्ते सारांशश्च। अयं गजवीरः करिणीभिः साकं क्षीराम्भोदेः मध्यभाजि त्रिगूढशैले क्रीडन् सन् स्वशक्त्या सकलजन्तून् अभ्यभवत् स्म। भवद्भक्तानां सर्वत्र उत्कर्ष लभते इति श्री मेल्पत्तूर् नारायण भट्टदिः अनेन श्लोकेन विशदीकरोति। धन्यवादः।